अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी गयाना यात्रायाः अन्तिमे दिने अद्य गयानादेशस्य संसदं सम्बोधयेत्। सममेव असौ गयानादेशे निवसता भारतीयसमुदायेन सममपि मेलनं कुर्यात्। प्रधानमन्त्रिणे नरेन्द्र मोदिने डोमिनिका देशपक्षतः सर्वोच्च सम्माननम्। यात्रावधौ अनेकेषां देशानां राष्ट्रप्रमुखैः समं द्विपक्षीयां मन्त्रणां कृतवान् प्रधानमन्त्री। कैरिकॉम इत्येतेन समं सम्बन्धसुदृढीकरणाय प्रधानमन्त्रिणः मोदिनः 7 प्रस्तावाः। भारत कैरिकॉम शिखर सम्मेलने विभिन्नक्षेत्रेषु सम्बन्धदृढीकरणार्थं जातः प्रकृष्टः विचारः। वक्फ इत्येतत् सम्बद्धं विधेयकमालक्ष्य निर्मितायाः संयुक्तसंसदीयसमितेः अद्य भवेत् मन्त्रणा। संसदः शीतकालिके सत्रे उपस्थापयिष्यते प्रतिवेदनं सम्बद्धम् इति सम्भाव्यते। अथ चाइना मास्टर्स बैडमिंटन इत्येतस्यां प्रतियोगितायां भारतस्य भव्यं प्रदर्शनं जायमानम्। पीवी सिन्धु मालविका बन्सोड लक्ष्यसेन सहितं सात्विकचिराग युगलमपि प्रागुपान्त्यचक्रं प्रविष्टवत्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः गयाना यात्रायाः अद्य अन्तिमं दिनमस्ति, यत्र असौ गयानादेशस्य संसदं सम्बोधयेत्। सममेव प्रधानमन्त्री नरेन्द्र मोदी गयानादेशे निवसता भारतीयसमुदायेन सममपि मेलनं कुर्यात्। तावत् प्रधानमन्त्री गयानास्थिते महात्मागान्धी स्मारके निर्मितां गान्धीप्रतिमाम् उद्दिश्य अथ आर्यसमाजस्मारके अपि स्वपक्षतः श्रद्धाञ्जलिं समर्पयेत्। एतदतिरिक्तं प्रधानमन्त्री मोदी गयानास्थिते इण्डियन् अराइवल मॉन्यूमेंट इत्यत्र अथ सरस्वती विद्यानिकेतन इति विद्यालयमपि गच्छेत्। प्रधानमन्त्री नरेन्द्र मोदी गयानादेशस्य यात्रायाम् अस्ति। तत्र असौ कैरिबिया देशानां प्रमुखान् मिलितवान्। भारत कैरिकॉम इति शिखर सम्मेलनात् पृथक् प्रधानमन्त्री नरेन्द्र मोदी डोमिनिका देशस्य प्रधानमन्त्रिणं रूजवेल्ट स्केरिट इत्येतं सम्मिल्य सर्वोच्च राष्ट्रिय पुरस्कारेण सम्मानार्थं तस्मै धन्यवादं प्रदत्तवान्। एषः पुरस्कारः कोविड महामारीकाले प्रधानमन्त्रिणः मोदिनः कूटनीतिक योगदानेन सममेव भारत डोमिनिका देशयोः सम्बन्धानां सुदृढीकरणपरां तदीयां प्रतिबद्धताम् आलक्ष्य प्रदत्तं गतः। प्रधानमन्त्री तावत् एतत् सम्माननं 40,100 कोटिभ्यः भारतीयेभ्यः समर्पितवान्। ये सम्मान केवल मेरा नहीं है, बल्कि भारत के 140 करोड़ लोगों का, उनके पुरुषार्थ का, उनके संस्कार का, उनकी परंपरा का ये सम्मान है। यह गहरे संतोष का विषय रहा है कि हम कोविड जैसी आपदा के समय डोमिनिका के लोगों की सहायता कर सके। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी सूरीनामदेशस्य राष्ट्रपतिं चन्द्रिका प्रसाद संतोखी इत्येतमपि मिलितवान्। अत्रान्तरे द्वयोः देशयोः मध्ये सहभागितापरा प्रगतिः समीक्षितं गता। प्रधानमन्त्री नरेन्द्र मोदी तावत् ट्रिनिडाद टोबैगो इत्यस्य देशस्य प्रधानमन्त्रिणा डॉक्टर कीथ क्रिस्टोफर रोली इत्येतेन समं द्विपक्षीयां मन्त्रणां विहितवान्। उभयोः देशयोः मध्ये खाद्यप्रसंस्करणम् अधिकृत्य सन्धिज्ञापनपत्राणाम् अपि आदानप्रदानं जातम्। सममेव प्रधानमन्त्री तत्र जॉर्ज टाउन इत्यत्र बार्बेडोस देशस्य प्रधानमन्त्रिपदासीनया मिया मोटली इत्येतया अथ बहामास देशस्य प्रधानमन्त्रिणा फिलिप डेविस इत्यमुना समं मेलनं कृतवान्।
युगपदेव प्रधानमन्त्री नरेन्द्र मोदी एंटिगुआ बार्बुडा इत्येतस्य प्रधानमन्त्रिणा गैस्टन ब्राउन इत्येतेन सममपि द्विपक्षीयां मन्त्रणां समाचर्य क्षेत्रीय वैश्विकप्रकरणानि चर्चितवान्। सहैव प्रधानमन्त्रिणा तत्र ग्रेनेडा देशस्य प्रधानमन्त्रिणा अथ सेंट लूसिया इत्यस्य देशस्य प्रधानमन्त्रिणा सममपि मेलनं समाचरितम्। प्रधानमन्त्री नरेन्द्र मोदी गयाना यात्रावधौ द्वितीयं भारत कैरिकॉम इति शिखरसम्मेलनं सम्बोधितवान्। अथ सदस्यदेशैः समं भविष्ये सहयोगसमेधनार्थम् असौ 7 मुख्यस्तम्भेषु आधारितं प्रस्तावविशेषम् उपस्थापितवान्। प्रधानमन्त्री नरेन्द्र मोदी अथ गयाना देशस्य राष्ट्रपति डॉ मोहम्मद इरफान अली इत्येषः जॉर्ज टाउन स्थले प्रतिनिधिमण्डलस्तरीयां वार्तां कृतवन्तौ। अत्रान्तरे द्वयोः देशयोः मध्ये अनेकेषु क्षेत्रेषु सहयोगसमेधनम् उद्दिश्य 10 सन्धिपत्राणि हस्ताक्षरितं गतानि। महाराष्ट्रे विधानसभा निर्वाचनम् उद्दिश्य गतसायं मतदानं सम्पन्नम्। महाराष्ट्रस्य सर्वेभ्यः 88+ विधानसभासनेभ्यः समाचरिते मतदाने प्रभूतसंख्यायां मतदातारः मतदानं विहितवन्तः। मतानां गणना नवंबर मासस्य 23 दिनाङ्के भविष्यति इति अवधेयास्पदम्। अपरत्र झारखंड विधानसभा निर्वाचनम् आलक्ष्य अपि अर्थात् ह्यः सायं मतदानं सम्पन्नम् अभवत्। झारखण्डे तावत् द्वितीये अन्तिमे च चरणे 12 जनपदेषु सुदृढसुरक्षापुरस्सरं मतदानम् अनुष्ठितम् अभवत्। राज्ये तत्रापि मतगणना नवंबर मासस्य 13 दिनाङ्के अनुष्ठास्यते। संसदः शीतकालिकसत्रात् पूर्वं प्रशासनेन नवंबर मासस्य 24 दिनाङ्के सर्वदलीयं समुपवेशनम् आहूतमस्ति। केन्द्रीय संसदीय कार्यमन्त्री किरेन रिजिजू इत्यसौ संसदः द्वयोः सदनयोः राजनीतिकदलानां नेतृभिः सह समुपवेशनं करिष्यति। रक्षामन्त्री राजनाथ सिंहः एतस्य समुपवेशनस्य अध्यक्षतां करिष्यति। वस्तुतः संसदः शीतकालिकं सत्रं नवंबर मासस्य 25 दिनाङ्कतः आरभ्य डिसेम्बर मासस्य 20 दिनाङ्कं यावत् अनुष्ठितं भविष्यति। परन्तु नवंबर मासस्य 26तमे दिनाङ्के संविधानदिवसस्य अवसरे लोकसभायां राज्यसभायां च समुपवेशनं न अनुष्ठितं भविष्यति इति अवधातव्यतथ्यम्। भारतस्य रक्षामन्त्री राजनाथ सिंहः स्वीय आधिकारिकयात्रायाः क्रमे ह्यः लावो PDR इत्याख्यं देशं प्राप्तवान्। रक्षामन्त्री राजनाथ सिंहः ह्यः प्रभृति नवंबर मासस्य 22 दिनाङ्कं यावत् एकादशे विशिष्टे आसियान् रक्षामन्त्रिसम्मेलने भागं गृह्णाति। एतत् सम्मेलनसमुद्देश्यं हि आसियान् देशैः सह द्विपक्षस्तरीयं रक्षासहयोगाधिक्यसंवर्धनमस्ति इति अवधेयास्पदम्। ह्यः तावत् रक्षामन्त्री राजनाथ सिंहः एतत् समुपवेशनक्रमे चीनदेशस्य राष्ट्रियरक्षामन्त्रिणम् एडमिरल् डोङ्ग जून् इत्येतम् अथ मलेशियादेशस्य रक्षामन्त्रिणं मोहम्मद खालिद नॉर्डिन इत्येतं च सम्मिल्य पृथक् पृथक् द्विपक्षस्तरीयम् उपवेशनं विहितवान्। लावो PDR इत्यस्य रक्षामन्त्रिणं जनरल् चान्स्मोन् चान्यालाथ इत्येतमपि सम्मिल्य रक्षामन्त्री राजनाथ सिंहः द्विपक्षस्तरीयम् उपवेशनं विहितवान्।